अथ श्रीमूकपञ्चशती स्तुतिशतकं श्लोकास् 11-15। राकाचन्द्रसमानकान्तिवदना नाकाधिराजस्तुता मूकानामपि कुर्वती सुरधनी नीकाशवाग्वैभवम्। श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरम्परा पशुपतेः आकारिणी राजते। जाता शीतलशैलतत्सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी। आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमाबिभ्रती कम्पायास्तटसीं निकापि तटिनी कारुण्यपाथोमयी। ऐक्यं येन विरच्यते हरतनौ दम्भावपुम्भावुके रेखा यत्कचसीं निशेखरदशां नैशाकरी गाहते। औन्नत्यं मुहुरेति येन समहान् मेनासकः सानुमान् कम्पातीरविहारिणा सशरणाः तेनैव धाम्ना वयम्। अक्ष्णोश्च स्तनयोः श्रिया श्रवणयोः बाहोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यन् पयोजन्मने। माधुर्येण गिरां गतेन मृदुना हंसां गणां ह्रेपयन् काञ्चीसीम्नि च कास्तिकोऽपि कविता सन्तानबीजाङ्कुरः। खण्डं चान्द्रमसंवतं समनिशं काञ्चीपुरे खेलनं कालायश्च वितस्करीं तनुरुचिं कर्णे जपे लोचने। तारुण्योष्मनखं पचं स्तनभरं जङ्घास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादयेदम्बिके।